உங்கள் கடிந்து ఓం శ్రీ గురుభ్యో నమః. హరిః ఓం. అథ శ్రీ సంక్షేప రామాయణం. శ్రీ విఘ్నేశ్వర ధ్యానం. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. వాగీశాధ్యాసు మనసః సర్వార్థానాముపక్రమే. యం నత్వా కృతకృత్యాః స్యుస్తం నమామి గజాననం. శ్రీ సరస్వతీ ప్రార్థనా దోర్భిర్యుక్తా చతుర్భిః స్ఫటికమణిమయీమక్షమాలాం దధానాం. హస్తేనైకేన పద్మం సితమపి చ శుకం పుస్తకం చాపరేణ భాసా కుందేందుశంఖ స్ఫటికమణినిభా భాసమానా సమానా. సా మే వాగ్దేవతేయం నివసతు వదనే సర్వదా సుప్రసన్నా. శ్రీ వాల్మీకి స్తుతిః. పూజంతం రామ రామేతి మధురం మధురాక్షరం. ఆరుహ్య కవితా శాఖాం వందే వాల్మీకి కోకిలం. వాల్మీకిర్మునిసింహస్య కవితా వనచారిణః. శృణ్వన్ రామ కథానాదం కో న యాతి పరాం గతిం. యః పిబన్ సతతం రామచరితామృత సాగరం. అతృప్తస్థం మునిం వందే సాచేత సమకల్మషం. శ్రీ హనుమత్స్తుతిః. అంజనానందనం వీరం జానకీ శోకనాశనం కబీషమక్షహంతారం వందే లంకాభయంకరం. ఆంజనేయమతిపాటలాననం కాంచనాద్రికమనీయ విగ్రహం పారిజాతతరుమూలవాసినం భావయామి భవమాననందనం. మనోజవం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాదాత్మజం వానరయూథముఖ్యం శ్రీరామదూతం శిరసా నమామి. శ్రీరామధ్యానం. వేదవేద్యే పురే పుంసి జాతే దశరథాత్మజే వేదః ప్రాచేతసాదాసీత్ సాక్షాద్ రామాయణాత్మనా. వైదేహీ సహితం సురద్రుమతలే హైమే మహామంటపే మధ్యే పుష్పకమాసనే మణిమయే వీరాసనే సుస్థితం. అగ్రే వాచయతి ప్రపంచనసుతే తత్వం మునిభ్యః పరం. వ్యాఖ్యాంతం వ్యాఖ్యాంతం భరతాదిభిః పరివృతం రామం భజే శ్యామలం. అథ శ్రీ సంక్షేప రామాయణం. తపస్వాధ్యాయనిరతం తపస్వీ వాగ్విదాంబరం నారదం పరిపప్రచ్ఛ వాల్మీకిర్మునిపుంగవం. కోన్వస్మిన్ సాంప్రతల్లోకే గుణవాన్ కశ్చ వీర్యవాన్ ధర్మజ్ఞశ్చ కృతజ్ఞశ్చ సత్యవాక్యో దృఢౌ వ్రతః చారిత్రేణ చ కో యుక్తః సర్వభూతేషు కోహితః. విద్వాన్ కః కः సమర్థశ్చ కశ్చైక ప్రియదర్శనః. ఆత్మవాన్ కోజిదక్రోధో ద్యుతిమాన్ కో న సూయకః. కస్య బిభ్యతి దేవాశ్చ జాతరోషస్య సంయుగే. ఏతదిచ్ఛామ్యహం శ్రోతుం పరం కౌతూహలం హి మే. మహర్షే త్వం సమర్థోసి జాతుమేవం విధం నరం. శ్రుత్వా చైతత్రిలోకజ్ఞే
त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् चुत्र निबर्हनः विपुलांसो महाबाहुः गम्भूग्रीवो महाहनुः मघोरस्को महेश्वासो कूटचत्रुररिन्द्रमः आजानुबाहु सुशिराः सुललाट सुविक्रमः समविभक्ताङ्कः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् सुपलक्षणः धर्मज्ञः सत्यछन्दश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्य समाधिमान् प्रजापति समश्रीमान् दाता रिपु निषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेद वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अधीनात्मा विचक्षणः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः आर्य सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोत्पेतः कौशल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवातिप्रियनन्दर्शनः वालाग्नि सदृश क्रोधे क्षमया पृथिवी समः धने तेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमम् ज्येष्ठं श्रेष्ठ गुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां इदर्युक्तं प्रकृतिप्रियकां यया यौवराज्येन संयोक्तु ऐचत्प्रीत्या महीपति तस्याभिक्षेम संभारान् दृष्ट्वान् भार्यात् कैकयी पूर्वं दत्तवरा देवी वरमेण मया च विवासनं च रामस्य वरदस्याभिक्षेसनम् सत्यसन्ध्यवसनात् राजा धर्मावशेन सय्यदः विवासयामास सुदं रामं दशरथः प्रियं सजगामवनं वीरः प्रतिज्ञानुमनुभालयन् पितुर्वचन् अचनत् निर्देशात् केकय्या प्रियकारणात् तं व्रजन्दं प्रियो प्राथा लक्ष्मणोऽनुजगामगः स्नेहात् विनय सम्पन्नः सुमित्रानन्दवर्धनः प्रादरं दयितो प्रादु सौभ्रात्र मनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताभ्येऽनुकथा रामं शशिनं रोहिणी यथा बौररनुकतो दूरं पित्रा दशशरे शरदेन च
शृङ्गीवेरमुरे सुदं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादादिपदिं प्रियम् गुहेन नहितो रामो लक्ष्मणेन च सीतया देवनेन वनं कद्वा नदीतीर्था बहुतकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसतं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशः तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतो वसिष्ठः प्रमुखैर्द्विजैः नियुज्यमानो राज्य नैच्छद्राज्यं महाबलः स जगाम वनं वीरो रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचद्भ्रातरं रामम् आर्यभावस्फुरस्कृतः तमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुराद्देशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतरं भरताग्रजः सकाममनवाप्यैव रामपादः पुरस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नगरस्य जनस्य च तत्र गमने मेकाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्ण्यं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाश्चैव जग्राहेन्द्रं शरासनं खड्गं च परमप्रीतः तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वदायासुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् वोद्युक्तान् सर्वरक्षसान् हरं त्रिशिरसं चैव दूषणं चैव रक्षसम् विजगानरणे रामं तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि 14 ततो ज्ञातिवदं श्रुत्वा रावणक्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमानः सुबहुसो मारीचेन स रावणः न विरोधो बलवता क्षयो रावण तेन ते अनादृश्यतु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपव्याह्यानुपात्मजौ जहार भार्यां रामस्य वृद्धं हत्वा जटायुषं वृद्धं च निहतं दृष्ट्वा कृतां श्रुत्वा च मैथिलीं
राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनम् तं निहत्य महाबाहुः ददाह स्वर्गदश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं क्षमाणां नर्मदिमुडाम् अभिगच्छेदि राघवं सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्बातीरे हनुमता सङ्गदो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः अदिदस्तद्यथा वृत्तं सीदयाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकं ततो वानरराजेन वैरानुकथनं प्रति रामायावेदिदं सर्वं प्रणयादुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यं वीर्येण राघवे राघव प्रत्ययातं तु दुन्दुभेकायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं विभेद च पुनस्तालान् सप्तैकेन महेशुना गिरिं रसातलं चैवं जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महतः निर्जगाम हरीश्वरः अनुमान्य तदा तारां सुग्रीवेण समागतः निजगान च तत्रैनं शरणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तत्राजे राघव प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दितृक्षुज्जनकात्मजां ततो गृत्रस्य वचनात् सम्भातेर्हनुमान् बली शतयोजनविस्तीर्णं पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्ती अशोकवनिकां गतां निवेदयित्वापि अज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्य च वैदेहीं मर्तयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि पूरमक्षं च निष्पिष्य गहनं समुभागमत् अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहात्वरान् मर्शयन् राक्षसान् वीरो यन्द्रिणस्तान् यतृक्षया ततो दत्त्वा पुरीं लङ्कां मृते सीतां च मैथिलीं
रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा दृष्टासीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदतेः समुद्रं शोभयामास शरैरादिप्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनात् चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुखावत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाना सा सीता विवेशज्वलनं सति ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं चराचरं शतवर्षिगणं दुष्टं राघवस्य महात्मनः अभीक्ष्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तथा रामो विज्वरः प्रमुमोतः देवदाप्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृद्वृतः भारद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पकं तत्समारुह्य नन्दीग्रामं ययौ तदा नन्दीग्रामे जटां हित्वा भ्रातर्भिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरावाप्तवान् प्रहस्तो मुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगाश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषा क्वचित् नार्याश्च विधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न वाताजं भयं किञ्चित् नापि ज्वर्कृतं तथा न चापि शुद्भयं तत्र न तस्करा भयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधा शतैरिष्ट्वा तथा बहुस्वर्णकैः गावं कोटयुक्तं दत्त्वा ब्रह्मलोकं प्रयास्यति असंख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् चतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति। इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संनितं यः पठेद्रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात्
स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिज्जनः पण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये श्रीमद्बालकाण्डे श्रीरामायणे कथा संक्षेपो नाम प्रथमः सर्गः समाप्तम्। एकश्लोकी सुन्दरकाण्डम्। यस्य श्री हनुमान् अनुग्रह बलात् तेनाबुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदहितां भङ्क्त्वा वनं राक्षसान् अक्षादीन् विनिहत्य वीक्ष्य दशकं दग्ध्वा पुरीं तां पुनः तेनाब्धिर्कविभिर्युतो यमनमत्तं रामचन्द्रं भजे। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन ओम नमः इति। मध्य मध्ये तां समर्पयामि। उच्छिष्टमालिका वृन्दबन्धुरतिस्मै विष्णुचित्ततनूजाय गोदाय नित्यमङ्गलं मङ्गलाशासनपरैर्मदाचार्य पुरोगमन् सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलं। मङ्गलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय गोदाय नित्यमङ्गलं। मङ्गलाशासनपरैर्मदाचार्य पुरोगमै सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलम्। ज्योतिष्ठमालिका गन्धबन्धुरजिष्णवे विष्णुचित्ततनूजाय गोदाय नित्यमङ्गलम्।
मङ्गलाशासनपरैर्मदाचार्य सर्वैश्च पूर्वैराचार्यै सकृदायास्तु मङ्गलम्। जय श्री राम, जय श्री राम।